पुनातो पुण्डरीकाक्ष पुनातो पुण्डरीकाक्ष पुनातो स्वस्ति न इन्द्रो वृद्धचरावाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टानेमिः स्वस्ति नो बृहस्पतिर्दधातु स्वस्ति स्वया विनाशाख्या पुण्यकल्याणवृद्धिदा विनायकप्रिया नित्यं त्वं च स्वस्ति ब्रुवन्तु नः शान्तिरान्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयं नः पशुभ्यः सुख